धूपं वनस्पतिरूपे नानागन्धेर्सुन्दरम् आग्नेयस्य देवानां धूपो धूमाग्रापयामि साक्षात् प्रत्यक्षदीपं दर्शयामि। साक्षात् प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरं दर्शयामि। नैवेद्यं ददाति। ॐ भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य ज्योतिरागं समर्पयामि। अमृतमस्मृतात्ममुदात्ममुदगण्डनिवेदयामि। ॐ प्राणेश्वराय ॐ पणेश्वराय ॐ ज्ञानेश्वराय ॐ दानेश्वराय ॐ समानेश्वराय मध्ये मध्ये अमृतपानक्रियामि। अमृतक्रियामि स्वप्रक्षालयामि पादौ प्रक्षालयामि मुखे शुद्धक्रियामनाय नमः। ताम्बूलार्थे अक्षमक्रियामि ताम्बूलक्रियामि अथ मङ्गलनीराजनं दर्शयामि। ॐ नीराजनं यादत्तं गृहाणो भुवन् श्रीमन्महागणाधिपतये नमः। आनन्दकर्पूरमङ्गलनीराजनं दर्शयामि। रक्षान्धारयामि नमस्करोमि। हर नमः पार्वतीपुत्राय श्रीमन्महागणाधिपतये नमः। शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीमन्महागणाधिपतये नमः। मन्त्रपुष्पाणि नमस्कारं क्रियामि। आत्मप्रदक्षिणमस्कारं क्रियामि। पुनः पूजां करिष्यामि। पूजयामि। चतुर्णाम्राभ्यां क्रियामि। सर्वोपलभ्यामि। यस्य सत्याजनामोक्तदौ पूजाद्यादिशुभं नूनं सम्पूर्णं सत्यं निवृत्तं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपान् यत्पूजितं मया देव परिपूर्णताभ्यो नमः। सुप्रीता प्रसन्नवदा बोधं एतत्र गणेशार्पणमस्ति भवन्तो भवन्तो अस्य जवानस्य महादेवतानुसारिद्रस्तो श्रीमन्महादेवतानुसारिद्रस्तो श्रीमन्महादेवतानुसारिद्रस्ताग्नामि। ॐ विपत्तकल्पं विशालोलां भुजौ लक्ष्मीनृसिंहस्वामिनां प्रमाणित्यम्। ॐ श्रीलक्ष्मीनृसिंहाय नमः। ॐ नारसिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ शम्भुराय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वात्मदाय नमः। ॐ शिवदय नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जीवरत्नाय नमः। ॐ पञ्चानाय नमः। ॐ परब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ जलमुखाय नमः। ॐ महात्माय नमः। ॐ महाप्रभवे नमः। ॐ निखिलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ ज्योतिरीक्षाय नमः। ॐ प्रतापनाय नमः। ॐ महाधनुष्राय नमः। ॐ प्राज्ञाय नमः। ॐ चन्द्रकोटिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यक्षुदोषणे नमः। ॐ दैत्यदानभञ्जनाय नमः। ॐ नवभद्राय नमः। ॐ महाभद्राय नमः। ॐ प्रभद्राय नमः। ॐ सुभद्राय नमः। ॐ कराळाय नमः। ॐ विकराळाय नमः। ॐ सर्वदक्षताय नमः। ॐ शिवकुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभुवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ वैमाधवाय नमः। ॐ रोक्षाय नमः। ॐ अक्षराय नमः। ॐ शर्वाय नमः। ॐ हनुमान्ये नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ नगास्त्राय नमः। ॐ नगास्त्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रभावे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिदायकाय नमः। ॐ भद्रधनुषाय नमः। ॐ भद्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकोपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुद्धभूतोत्ताय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदप्रबुद्ध्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साय नमः। ॐ श्रीवासाय नमः। ॐ जगत्काव्याय नमः। ॐ दुर्गयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकाय नमः। ॐ द्रौपदे नमः। ॐ परमात्मने नमः। ॐ परज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ दुर्गेशाय नमः। ॐ वरदत्ताय नमः। ॐ परस्मैरामणे नमः। ॐ सच्चिदानन्दराय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। ॐ श्रीलक्ष्मीनृसिंहपरब्रह्मणे नानाविधं हरिवरत्र पुष्पाक्षोप्रियामि। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद श्रीधं श्रीं ह्रीं श्री महालक्ष्मी नमः। ॐ। पद्माय नमः ओम शुचे नमः ओम स्वाहाय नमः ओम स्वधाय नमः ओम धन्याय नमः ओम मन्ये नमः ओम लक्ष्मी नमः ओम नित्यपुष्टाय नमः ओम विभावये नमः ओम आदित्याय नमः ओम दित्याय नमः ओम दीप्ताय नमः ओम वसुधाय नमः ओम वसुधारिण्ये नमः ओम कमलाय नमः ओम कान्ताय नमः ओम कामाक्षे नमः ओम क्रोधसम्भवाय नमः ओम मनप्रदाय नमः ओम पुत्रये नमः ओम मनकाय नमः ओम हरिवल्लभाय नमः ओम अशोकाय नमः ओम प्रदाय नमः ओम दीप्ताय नमः ओम लोकशोकविनाशिने नमः ओम धर्मनिलयाय नमः ओम करुणाय नमः ओम लोकमात्रे नमः ओम पद्मप्रियाय नमः ओम पद्महस्ताय नमः ओम पद्माक्षे नमः ओम पद्मसुन्दर्यै नमः ओम पद्मोद्भवाय नमः ओम पद्ममुख्ये नमः ओम पद्मनाभप्रियाय नमः ओम रमाय नमः ओम पद्ममालकाय नमः ओम देव्ये नमः ओम पद्मिन्ये नमः ओम पद्मगन्धिन्ये नमः ओम पुण्यगन्धाय नमः ओम सुप्रसन्नाय नमः ओम प्रसादे नमः ओम प्रभाये नमः ओम चन्द्रवदनाय नमः ओम चन्द्राय नमः ओम चन्द्रसोदर्यै नमः ओम चतुर्भुजाय नमः ओम चन्द्ररूपाय नमः ओम इन्दिराय नमः ओम इन्दुशीधराय नमः ओम आह्लादिन्ये नमः ओम पुष्टे नमः ओम शिवाय नमः ओम शिवदत्ते नमः ओम सत्ये नमः ओम विमलाय नमः ओम विष्णुजन्ये नमः ओम दारिद्र्यनाशिन्ये नमः ओम प्रीतिपुष्करण्ये नमः ओम शान्ताय नमः ओम शुक्लमाल्याम्बराय नमः ओम श्रिये नमः ओम भास्करे नमः ओम विपरण्याय नमः ओम वरारोहाय नमः ओम वसुप्रदाय नमः ओम शुभाय नमः ओम हिरण्यप्राकाराय नमः ओम समुद्रतनयाय नमः ओम जयाय नमः ओम मङ्गलादेव्यै नमः ओम विष्णुवक्षरस्ताय नमः ओम विष्णुपत्ये नमः ओम प्रसन्नाक्षाय नमः ओम नारायणसमास्थिताय नमः ओम दारिद्र्यध्वंसिन्ये नमः ओम देव्यै नमः ओम सर्वोपद्रवारिण्ये नमः ओम नवदुर्गाय नमः ओम महाकाव्याय नमः ओम ब्रह्मविष्णुवात्मकाय नमः ओम त्रिकारणसम्पन्नाय नमः ओम भुवनेश्वरी श्री महालक्ष्मीदेवताभ्यो नानाविधं परिमलपत्रपुष्पाणि समर्पयामि। ओम रामाय रामभद्राय रामचन्द्राय दशे रघुनाथाय नाथाय सीताय पतये नमः। आपदां भवत्तारं दातर्पदां लोकाभिरामं सीतां भूयो म्यम्यम्। ओम श्रीं राम राम रामाय नमः। ओम रामभद्राय रामचन्द्राय नमः। ओम शाश्वतां राजीवलोचनाय श्रीमते नमः। ओम राजेन्द्रं जानकीवल्लभाय नमः। जयिताय नमः। ओम सीतामित्रञ्जनात्मं विश्वामित्रं कान्तं शरणात्मं नमः। वालिब्रह्मणां सत्यवादिनं सत्यविक्रमं सत्यव्रतां दानं सुधां सदां कौसलेयं भरद्वसेन नमः। विराजितां विश्ववित्राद्य नमः। हर गोविन्दं शीघ्रं तारकान्ते वेदान्ते वेदान्ते नमः। भवरोगस्वेण दुर्धर्मोऽप्यं गुणाभ्यां नमः। त्रिविक्रमां लोकात्मं जातिवेत्रां नमः। त्रिलोकरक्षयां धर्मेण दण्डकाण्डवज्ञं वल्यं पुत्रवज्ञं वरप्रदां नमः। जितेन्द्रियं तत्त्वजितां विश्वानन्दाभ्यां नमः। चित्रगोष्ठमाश्रम जयन्ततां सर्वदैवाय नमः। भूतवाञ्जीवनाय मायामित्र महादेवाय महाभुजाय सौम्यां ब्रह्मण्यां नमः। मनुषामस्यां महायोगिनं महोदरं सुग्रीवे सिद्धराजं तरुण ज्ञानप्रदाय नमः। आदिपुरुषां पुरुषां महावृक्षं पुण्यदाय नमः। पुराणपुरुषोत्तमं भगवान् गुरुवान् भगवान् नमः। आनन्दगुणं धीरां धीरोदात्मनोत्तमां माया मण्डलत्रयं महादेव शीतुर्देव नमः। जितवासुदेव हरिं श्यामानन्दसुन्दर शूराय नमः। पीतवासमुद्रं सर्वयज्ञात्मज्ञे नमः। जरामनोजितविशेषविद्रात्रे नमः। विभीषणविद्रात्रे नमः। सर्वमुदपरमात्रे नमः। परब्रह्मणे सत्याग्रहाय नमः। परस्मै ज्योतिषे परस्मै दाम्य पराक्रमप्राप्ताय परेशाय नमः। वाराणां पाराय नमः। सर्वदेवात्मकाय नमः। श्रीं सीतारामचन्द्रपरब्रह्मणे नमः। नानाविधं परिमलपत्रपुष्पाक्षं क्रियामि। धूपमाग्रापयामि। ॐ वनस्पतिभ्ये नानागन्धेषुमिदम् आग्नेयसर्वदेवानां धूपोऽयं धूमाग्रापयामि। साक्षात् प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरं प्रियामि नैवेद्यं ददाति। ॐ भूर्भुवस्सुवः तस्य गुरवयेन्यं भगवद्योग्यादौ उपप्रियामि अमृतमस्मि श्रीमहादेवताभ्यं खण्डशर्कराय गुरोपं गुरोदकनिवेदकं स्वाहा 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 चौद्यन्तिमाय स्वाहा निवेदयामि निवेदयामि निवेदयामि। हस्तो प्रक्षालयामि, पादौ प्रक्षालयामि, मुखे शुद्धक्रियामि मनोन्मनाय नमः। ताम्बूलार्घ्यक्रियामि, ताम्बूलक्रियामि। अथ मङ्गलनीराजनं ददाति। ॐ। नीराजनं नीराजनानन्तरं शुद्धायं क्रियां रक्षां धारयं करोमि। श्रीमद्रमारमणगोविन्दो हरिं ॐ तत्पुरुषाय वक्रतुण्डाय धीमहि तन्नो दन्तिज्योतिरात्। नारायणज्ञ वासुदेव तन्नो विष्णुज्योतिरात्। महादेव्यै विद्महे विष्णुपदे ज्योतिरात्। ॐ वज्रनखाय देवीक्षं तन्नो नाथज्योतिरात्। दाशरथज्ञ सीतावल्लभाय तन्नो रामचन्द्रज्योतिरात्। जनकपुत्रे रामपते तन्नो सीताज्योतिरात्। दाशरथज्ञ रामाय तन्नो विष्णुज्योतिरात्। आञ्जनेयज्ञ वायुपुत्रे तन्नो ज्योतिरात्। सूर्यपुत्रे विघ्नपुत्रे तन्नो ज्योतिरात्। ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्मात्मा शिवोऽहं अस्मद्देवताभ्यो समर्पयामि आत्मर्पयामि। पुनः पूजां करिष्ये पूजयामि चिन्तां क्रियामि सर्वोपचार क्रियामि। यस्य विद्याधरामो पूजाक्रियादिशोऽप्यं क्रियाहीन परमेश्वरं यत्नुर्वात्मश्री महादेवताभ्यं सुप्रेतात्मनता भूतं एतत् परमेश्वरे परं श्रीभवन्तो भवन्तो अस्मानस्य श्रीमहालक्ष्मी देवता सम्पूर्णम् अनुग्रहसा सिद्धिरस्य भवन्तो भवन्तु सत्याः सन्तो यजमानस्य कामाः। हरिः ओम्। ओम हरि ओम। ओम आजम प्रणय न्यायम विवाय स्वाहा। ओम नारायणाय स्वाहा। मनुवाय स्वाहा। अष्टवृक्षाय गोविंद विष्णुवे नमः। ओम मधुसूदनाय नमः। ओम त्रिविक्रमाय नमः। ओम श्रीधराय नमः। ओम सुपद्मनाभाय नमः। ओम दामोदरं कृष्णवासुदेवाय नमः। प्रद्युम्नाय नमः। नमः। ओम नारसिंहाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्ण विष्णुने नमो नमः। अद्य भूतविद्वान् संगठितं दिने दिने श्री भवानी कृष्ण देवता संपूर्ण अनुग्रहाय दत्तं श्री भवानी कृष्ण देवता अत्यंत विशेष करिष्ये। ओंकार संयुक्त नित्यं दायित्वं कामलं मोक्षं दिव्यं ओंकार श्री भवानी देवता अर्पयामि आहुयामि पादयोः पादोर्पयामि समर्पयामि समर्पयामि। ओम श्रीद्वाद्यमहं तस्याम् अघोषेम् अनुबन्धं संयुक्ताभिषेकयोगनं ओम अक्षोत्राभ्यां दशमग्निभ्यां पाद्मे मध्यमाभ्यां अनेकाभ्यां पाद्मे कलश्यत्वात्मे चतुष्टाभ्यां पाद्मे श्रीयस्वात्मे शिखात्मे शौचायुत्वात्मे नेत्रत्वात्मे अष्टावरुद्धबन्धनं अदध्यानम्। ओम आपातनवसरं मानवं अष्टोगा प्राणवागान्यपञ्चायति ब्रह्माण्डव्याप्तिर्भवमानवलिङ्गैः कण्ठे कालकपतैरागण्डवदनरसं रक्षारुद्राक्षराहुवामूर्तिवेदां रुद्रास्य रुद्रसौन्दर्यमुख्यम्। ओम महागणाधिपतये नमः। ओम शञ्चमे यश्चमे प्रियञ्चमे कामश्चमे कामशं वस्यशमे शशमे वयशमे ओम शांति शांति शांति। श्री भवानी देवताभ्यो नमः। ओम नरमलप्रियामि। ओम स्नानं। ओम आप्याय स्वसमे दीक्षितसंस्कृतिं भवावासिकते श्री भवानी देवताभ्यो क्षीरप्रियामि। ओम दधिक्रावणो कारचन्द्रसवायनरं सुरघ्नं काकरतं प्रणायुगं सिद्धार्थतं श्री भवानी कृष्ण देवताभ्यो नमः। प्रज्ञासमयामि। ओम। शुक्रनियन्त्रेण बुधामन्त्रेण श्रीदेवतार्पणमात्मक्रियामि मधो वार्तायते मधो चन्द्रमात्मकोसें मधुमत्पादोषं श्रीभवानीताभ्यो नमः मधुना स्तवयामि। ॐ साधु उपसिद्धासि भवानीताभ्यो नमः षट्कर्पयामि। ॐ नमो भगवते रुद्राय। ॐ नमो नमस्ते रुद्राय नमः। नमस्ते धर्मणे बाहुभ्यां ते नमः। याते विश्वतमाशिवं बभूवते नमः। शिवा शरव्याय तव्यां तव्यां याते शिवातनुरघोरापापकाशिनीं प्रियानस्तनवाशितमयागिरिजन्ताविचाक्षीं यामिषं गिरिजन्तरस्य दत्तवीं शिवां गिरिप्रदां कुर्मां सेवदण्ड्यरं शिवेन रसात्वा गिरिजाच्छवधामसीं यथा मृदुम् अर्थवजदक्षाप्नोते व्योक्षगम् अहैव सर्वान् असौ यस्तां अरुणोत्तरम् एषे मां रुद्रागतो दिक्षु स्थिता सहस्रविषयं असत्पदेयदिवो विलोकितां उतैनं गोपदार्यं उतैनं विश्वाभूतान्तव्याघ्नः नमोऽस्तु नीलशिवाय सहस्राक्षाय विषये अथो ये सत्त्वानन्तेभ्यो नमः प्रमुचयोरानियोज्यां या सदाशयोपाम् अवसहस्राक्षदेशदें विशेषविद्यानां स्वाश्वनाभ्वां वेद्यन्तं शपथनशल्यवाणवायुताम् अनेकशेषवाप्रसङ्गतिं याते एते निरीक्षणस्य वपुरेणवं यास्मान् विश्वस्याभ्यां नमस्य स्वायुधायानां उभाभ्यां जनमं बाहुभ्यां ब्रह्मणीं हरिवेदमोहितस्मान् अधो विष्णुवारस्मिन् नमस्ते स्वगं विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालात्रयगन्धाय मृत्युञ्जय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो जयन्यभारवीसेनान्यभिशान्तवते नमो नमो वृक्षेभ्यो ऋगेशेभ्यो गुरूणां पदे नमो नमो तस्मिन् श्रीमते पतेनां पदये नमो नमो वृषाय व्याधने नानां पदये नमो नमो ऋगेशाय ओमिधने पुष्टानां पदये नमो नमो नरिकेशाय ओमिधने पुष्टानां पदये नमो नमो भवते वरस्पदवतेनां पदये नमो नमो रावणक्षेत्राणां पदये नमो नमो सूताञ्जानानां पदये नमो नमो रोहिताय वृक्षाणां पदये नमो नमो मन्त्रिणे वृक्षाणां पदये नमो नमो भुवन्तये वायुवस्पदावतेनां पदये नमो नमो चेद्घोषाय विजयसीनां पदयेनां पदये नमो संहितादावधेयं सर्वनां पदये नमो नमः। नमः सहमानाय व्याधिनां व्याधिनां पदये नमो नमः भगवान् सेनानां पदये नमो नमो निःशयतस्कराणां पदये नमो जयसायुनां पदये जयविद्यानां पदये नमो नमो श्रीमद्भगवन्तानां पदये नमः श्रीजनानां पदये नमो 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 नमः नमो भवाय नमो प्रियाय नमो अभीष्टाय नमः आशुषे नमो अरोम रणं सोमाय अग्रेक्षे दुर्गेशे नमस्काराय नमः शम्भवे नमः सीताय नमः हिरण्याय काट्याय वरेष्ठाय नमः हृदयाय वेष्टाय। देवानागन्धेभ्यो नमो श्रीयेभ्यो नमो विष्णुकेभ्यो नमो आर्यदेभ्यः त्रापे अन्तस्सैतान् येषां पुरुषाणामेषां वसूनां मा रौमयेषुं याते शिवात्मस्वास्वाभिजीं शिवार्थस्वैजीं तयानमुयोसेतीं इमा गोत्रस्य वग्ने क्षेत्रीरप्राण्यवतीं यथा संस्कृतेषु श्रीरामस्मात्रं पुराणो रुद्रोतनं श्रीदीक्षे यच्चञ्जयोत्सवं मानो महादुर्गमानक्षतमौषधं मानोपदेकरं मोदमात्रं प्रियपुरुषं मानस्वोकितने मानायुष्मानोष्मानश्वशीर्षं वीरन्नास्वतीयतीं वीरान्वीतीम् आराते उन्मेषध्वनिस्त्वं रक्षणिविविधान् जनशुद्राणां सुदेशुरगतिगान् प्रणोदिशुप्रत्येषु अवस्थिरं कृष्णैकस्वतन्त्र्यान् मेघष्टमशिवत्नाभवान् परमे वृक्षाय सन्निधायितिमसाङ्कृतार्थीं विक्रीतरोचनस्य शुभवरं यास्ते सहस्रमिहेतयोत्तरितां सहस्रां सहस्रभावस्तवेदयं तासामीशानो पराचीनां काकृतिं सहस्रां सहस्रयुग्मन्यां तेषां सन्तन्नासंवसीम् अस्मिन् तक्ष्वादीं नीलग्रीवाष्टिघण्टा सर्वादक्षमादरान् नीलग्रीवाष्टिघण्टायुगं ये वृक्षोत्तरानीलग्रीवरोहितान् ये भूतां दृश्यानकवचनः यन्येषु जिन्वाज्ञान् ये पदामृतक्षेत्रबुधावधरम् ये देवं सुगामसिंहरम् एतावन्तश्च भूयास्यस्रें तेषां सन्दमात्मसें नमो प्रेभ्यो ये दक्षिणेशां वेदानि त्रयम्बकं यजामहे सुगन्धं शिवधनं पूर्वागन्धनां मुख्योक्षमां यो एते सहस्रमेषां भाषां मुख्योक्त्यान्तवें तान् स्वाहा स्वाहा प्राणानां रुद्रमाशान्तरं तेनान्यनाभ्य स्वां नमो रुद्रविष्णुस्य वाहिं राघवम् इदं ॐ शान्ति शान्ति शान्तिः। ॐ दक्षिणोराणि महेन्द्रापुरिज्ञाय गात्मकृते देवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्य षण्णो सिद्धिपदेशोष्पदें ॐ शान्ति शान्ति शान्तिः। भद्रं कन्यं श्यामदेवाः भद्रं पश्येमाक्षभिर्यत्राः शिरेरङ्गे सुष्ठुवां यशेमते विकायों स्वस्तिरञ्जुष्टवां स्वस्तिनः पूषा विश्वेदाः स्वस्तिनस्ताक्षविष्णेः स्वस्तितारों ॐ शान्ति शान्ति शान्तिः। श्रीभुवन्युताभ्यमुत्यामि शान्त्यामि। ॐ भूर्भुवस्वः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुन्धनामुच्योर्मुक्षीयमामृतादौ श्रीभवानी देवताभ्यो नमः। भस्मविलेपयामि। ॐ गन्धद्वारां द्वादशां चपुष्टां दर्शनीयं निष्परिगं सर्वभूतानां सा मोक्षे श्रियं श्रीभुवनसुताभ्यो नमः। श्रीगन्धां धारयामि गन्धस्योपरि अलङ्करणार्थे अक्षरमुपयामि पुष्पाशुपयामि। इदं त्रिगुणाकारतनेत्रजत्यायुधं जन्मवासंवारमेघविघ्नशिवार्पणम् विशाखे बिल्वपत्रैश्च छिद्रैः कोमलैक्षुपैः तव पूजां करिष्यामि एकविघ्नशिवार्पणम्। काशीक्षेत्रे वासं च कालभैरवदर्शनम् गयाप्रियागमे दृष्ट्वा एकविघ्नशिवार्पणम्। उमैलासदेवेशं वाहनं नन्दिशङ्करम् मुच्यते सर्वपापेभ्यो एकविघ्नशिवार्पणम्। एकं च बिल्वपत्रैश्च कोटियज्ञफलं लभेत् महादेव्यैश्च पूजार्थम् एकविघ्नशिवार्पणम्। श्रीभगवद्गीताभ्यो नमः। ओं शिवाय नमः। ओं महेश्वर शम्भुवेन्द्रनाग्ने नमः। ओं शेखराय नमः। वामदेवाय नमः। ओं विरूपाक्षान्तपर्णे निर्गोविदाय नमः। ओं शङ्कराय शूलपाणे नमः। ओं खट्वाङ्गने विष्णुवल्लभाय नमः। ओं शिवविष्टाय नमः। ओं अम्बिकानां श्रीकण्ठानं भक्तवत्सलं भवानं शर्वाय नमः। ओं पशुपतये नमः। रुद्राय नमः। भूतपतये नमः। सानवे नमः। ओं महेरुद्राय नमः। दिगम्बरं श्रमो देवनेकात्मकात्मकाय नमः। ओं शुद्धविग्रहाय शाश्वताय नमः। ओं खण्डभक्षणविजयाय नमः। वाशुविमोचकाय नमः। ओं मृडाय नमः। पशुपतये देवाय नमः। महादेव्याय नमः। गुरुदेवाय नमः। ओं दक्षात्महराय बलाय नमः। वेत्रे नमः। सहस्राक्षाय नमः। सहस्रपादभ्यामन्तापारकाय परमेश्वरब्रह्मणे नमः। श्रीभगवद्गीताभ्यामि भगवान्। ओं मनस्तत्त्वे नानागन्धेषुमिदम् आग्नेयदेवानां धूपधूमाग्रावयामि। साक्षात् प्रत्यक्षदीपं दर्शयामि। साक्षात् प्रत्यक्षदीपं दर्शयामि। धूपदीपं दयामि नैवेद्यददामि। ॐ भूर्भुवः तत्सवितुर्वरेण्यं भर्गो ज्योतिरातुं ज्योतियामि अमृतमत्मो श्रीभगवद्गीतार्थं खण्डचक्राणि स्वाहा जय स्वाहा जय स्वाहा अश्ववृक्षयामि मुखे क्रियां नमो मनानां ताम्बूलार्थे अक्षमर्पयामि। ताम्बूलचूर्णानन्तरं शुद्धामर्पयामि रक्षां करोमि। हर नमः पार्वती पतये हर महादेव हरम् अधमङ्गलीराजनं दर्शयामि। रक्षान्धार्यं करोमि। हर नमः पार्वतीपतये हर महादेव हरम्। ॐ ज्योतिर्मृद्यां ज्योतिर्देव्य मौनमुखे वेणोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमः पादविक्रमणाय नमः। अघोरे भोगघोरेभ्यो घोरभूतेभ्यो तत्पुरुषाय वक्रतुण्डाय तन्नोद्योर्य आदौ तत्पुरुषाय महादेव तन्नोद्योर्य आदौ आद्याय धूमार्तिमे तन्नोद्योर्य आदौ भास्कराय महाद्युतराय तन्नो आदित्यद्योर्य आदौ ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्मात्मा शिवो मे अश्वन्तेभ्यो देवताभ्यं दिव्यं पुष्पान् आत्मप्रवृत्यामि पुनः पूजां जगदीश्वरं पूजयामि। चक्रमादवराभ्यां तर्भोऽभ्यर्पयामि यस्य सूर्यानामोऽक्षरो पूजाभ्यादिषु न्यूनसम्पूर्णव्याधि त्रयीण क्रियाहीन भक्तिहीन परमेश्वराकृतिभ्यां सुप्रीतात्मविदुं ये तत्परं परमेश्वरमानस्य गोत्रं गोत्रमानस्य वंशमानस्य शरीर आरोग्यदायित्वद्वारा भगवान् कृष्णदेवतां सम्पूर्ण साहित्यस्य भवन्तो भवन्तो। शुभगं शुभं शुभगं शुभं शुभगं सुविद्यासन्तं यजमानस्य कामाहं हरिः ओम्।